मानो विदन् विव्याधिनो मो आभिव्याधिनो विदन् आराच्छारव्या अस्मद्विषूचीरिन्द्रपातय विश्वञ्चो अस्मच्छरावः पतन्तु ये अस्ताये चास्याः दैवीर्मनुष्येशवो ममामित्रान् विविध्यत यो नस्वो यो अराणः सजात उत निष्ट्यो यो अस्माओ अभिदासाति रुद्रश्चारव्यायैतान् ममामित्रान् विविध्यतु यः सपत्नो यो सपत्नो यश्चद्विषञ्छपातिनः देवास्तं सर्वे धूर्वन्दो ब्रह्मवर्मममान्तरम् अदारसृद्भवतु देवसोमास्मिन् यज्ञे मारुतो मृडतानः मानो विददभिभामो अशस्तिर्मानो विदद्वृजिनाद्वेष्याय यो अद्य सैन्यो वधो घायूनामुदीराते युवं तं मित्रावरुणावस्मद्यावयतम्बरी इतश्च यदमुतश्च यद्वधं वारुणयावय विमहच्छर्मा यच्छवरीयो यावयावधं शासयित्था महाओ अस्य मित्रसाहो अस्त्रितः न यस्य हन्यते सखा न जीयते कदाचन स्वस्तिदा विशाम्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु नः सोमप आभयङ्करः विना इन्द्रमृधो जहिनी च यच्छ पृतन्यतः अधमं गामयातमो यो अस्माओ अभिदासाति विरक्षो विमृधो जहि विवृत्रस्य हनूरुज विमन्युमिन्द्रवृत्रः न मित्रस्याभिदासातः अपेन्द्रद्विषतो मनोपजिज्यासतो वधं विमहच्छर्मा यच्छवरीयो यावयावधम् मानो विदन् विव्याधिनो मो आभिव्याधिनो विदन् आराच्छारव्या अस्मद्विषूचीरिन्द्रपातय विश्वञ्चो अस्मच्छरावः पतन्तु ये अस्ताये चास्याः दैवीर्मनुष्येशवो ममामित्रान् विविध्यत यो नस्वो यो अराणः सजात उत निष्ट्यो यो अस्माओ अभिदासाति रुद्रश्चारव्यायैतान् ममामित्रान् विविध्यतु यः सपत्नो यो सपत्नो यश्चद्विषञ्छपातिनः देवास्तं सर्वे धूर्वन्दो ब्रह्मवर्मममान्तरम् अदारसृद्भवतु देवसोमास्मिन् यज्ञे मारुतो मृडतानः मानो विददभिभामो अशस्तिर्मानो विदद्वृजिनाद्वेष्याय यो अद्य सैन्यो वधो घायूनामुदीराते युवं तं मित्रावरुणावस्मद्यावयतम्बरी इतश्च यदमुतश्च यद्वधं वारुणयावय विमहच्छर्मा यच्छवरीयो यावयावधं शासयित्था महाओ अस्य मित्रसाहो अस्त्रितः न यस्य हन्यते सखा न जीयते कदाचन स्वस्तिदा विशाम्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुरयेतु नः सोमप आभयङ्करः विना इन्द्रमृधो जहिनी च यच्छ पृतन्यतः अधमं गामयातमो यो अस्माओ अभिदासाति विरक्षो विमृधो जहि विवृत्रस्य हनूरुज
विमन्युमिन्द्रवृत्रहन्न मित्रस्याभिदासातः अपेन्द्रद्विषतो मनोपजिज्ञासतो वधम् विमहच्छर्मायच्छवरीयो यावया वधम्।